धैर्य, स्थिरता और कर्म की गहरी समझ। जब जीवन में विलंब, परीक्षा या बार बार रुकावटें आने लगे, तब स्मरण करें न्याय के देवता छायापुत्र भगवान शनैश्चर का। ओम शनैश्चराय विद्महे छायापुत्राय धीमहि। यह मंत्र शनिदेव की उस कृपा को जागृत करता है जो हमें दंड नहीं बल्कि कर्म सुधार और आत्मबल सिखाती है। यह मंत्र धैर्य और सहन शक्ति बढ़ाता है, नकारात्मक कर्म प्रभाव को शांत करने में सहायक माना जाता है, भय, अपराध बोध और मानसिक दबाव को कम करता है और जीवन में अनुशासन व स्थिरता लाता है। आंखें बंद करें, श्वास को धीमा और गहरा करें और शनिदेव के शांत न्यायपूर्ण स्वरूप में स्वयं को समर्पित करें। ओम शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। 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 ओम
सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ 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 सनश्चराय विद्महे छायापुत्राय धीमहि
तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे
छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ
सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि
तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे
छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ
सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि
तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे
छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ
सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि
तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे
छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ
सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ सनश्चराय विद्महे छायापुत्राय धीमहि
तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात्। अगर इस मंत्र के जाप से आपके मन में स्थिरता और स्वीकार का भाव आया हो तो इस वीडियो को लाइक करें ताकि शनिदेव की न्यायपूर्ण ऊर्जा औरों तक भी पहुँचे। दिव्य शक्तियाँ चैनल को सब्सक्राइब करें ऐसे ही कर्म, धैर्य और आत्मबल देने वाले मंत्रों के लिए और कमेंट में श्रद्धा से लिखें ओम शनैश्चराय नमः ताकि आपकी साधना और भी सशक्त हो। स्मरण रखें, शनिदेव देर करते हैं पर अन्याय नहीं। तन्न मंद प्रचोदयात्।